लास्ट दो पैराग्राफ। आतिष्ठे ममश्मानमश्मे वत्वग्स्थिरा भव अभितिष्ठ पृतन्यतः सहस्रपृतनायतः इयन्नार्युपब्रूते राजानावपन्ति दीर्घायुरस्तु मे पतिर्जीवातु शरदः शतम् तुभ्यमग्ने तुभ्यमग्ने पर्यवहन् सूर्यां वहतु नासः पुनः पतिभ्यो जायान्त अग्ने प्रजया ध्रुव, सह। आप मुझे व्हाट्सएप में वो पेज भेजो। जी गुरु हाँ जी। बोलो बोलो। हाँ। पुनः पतिभ्यो पुनः पत्नी मग्निरदादायुषा सह वर्चसा दीर्घायुरस्यायः पतिः स एतु शरदः शतम् विश्वा उत त्वया वयं धारा उदन्या इव अतिगाहे महिद्विषः यदस्य कर्मणोऽत्यरीरिचं यद्वान्यूनमिह करम् अग्नि अग्निष्टस्विष्टकृद्विद्वान् सर्वगुं सुहुतं करोतु मे अग्नये स्विष्टकृते सुहुत हुत आहुतीनां कामानागुं समर्थयित्रे। मंत्र मंदार यहाँ नहीं है मैनकोट में। है गुरु जी, अंदर कबाट में है गुरु जी। किस साइड में है? वो बिस्तर के पास वाला कबाट में है गुरु जी। अच्छा वो नहीं है क्या? नहीं गुरु जी। बोलो आप। आतिष्ठे ममश्मानमश्मे वत्वग्स्थिरा भव अभितिष्ठ। आतिष्ठे ममश्मानमश्मे वत्वग्स्थिरा भव अभितिष्ठ पृतन्यतः सहस्वपृतनायतः इयन्नार्युपब्रूतेऽग्नौ लाजाना वपन्ति दीर्घायुरस्तु मे पतिर्जीवातु शरदः शतम् तुभ्यमग्ने पर्यवहन् सूर्यां वहतु नासः पुनः पतिभ्यो जायान्द अग्ने प्रजया सह पुनः पत्नीमग्निरदादायुषा सह वर्चसा दीर्घायुरस्यायः पतिः स एतु शरदः शतम् विश्वा उत त्वया वयं धारा उदन्या इव अतिगाहे महिद्विषः यदस्य कर्मणोऽत्यरीरिचं यद्वान्यूनमिह करम् अग्नि अग्निष्टत्विष्टकृद्विद्वान् सद्भग्नस्विष्टगुं सुहुतं करोतु मे अग्नये स्विष्टकृते सुहुत हुत आहुतीनां कामानागुं समर्थयित्रे। ओम श्री हयग्रीवाय नमः। श्री श्री गुरुभ्यो नमः। हरि ओम। ये भद्वश्चन्द्रम् ये भद्भश्चन् ये भद्भश्चन्द्रम् वहुतुं यक्ष्मा हुतुं यक्ष्मा बहुतुं यक्ष्मा बहुतुं यक्ष्मा वहुतुं यक्ष्मा वहुतुं यक्ष्मा यक्ष्मायन्ति जनागुम् अलो
यक्ष्मायन्ति जनागुम् अनो यक्ष्मायन्ति जनागुम् अनो यक्ष्मा अनु ये वध्वश्चन्द्रं वहुतं यक्ष्मायन्ति जनागुम् अनो ये ये वध्वश्च वध्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनागुम् अनो ये वध्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनागुम् अनो पुनस्तान्यज्ञिया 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 पुनस्तान्यज्ञियः यज्ञिया देवानयन्तु यज्ञिया देवानयन्तु यज्ञिया देवानयन्तु यज्ञिया देवानयन्तु नयन्तु यत आगताः नयन्तु यत आगताः नयन्तु यत आगताः नयन्तु यत आगताः यज्ञिया देवानयन्तु यत आगताः यज्ञिया देवानयन्तु यत आगताः यज्ञिया देवानयन्तु यत आगताः यज्ञिया देवानयन्तु यत आगताः पुनस्तान्यज्ञिया देवानयन्तु यत आगताः पुनस्तान्यज्ञिया देवानयन्तु यत आगताः पुनस्तान्यज्ञिया देवानयन्तु यत आगताः पुनस्तान्यज्ञिया देवानयन्तु यत आगताः ये वध्वश्चन्द्रं वहतुं यक्ष्मायन्ति जनागुम् अनो पुनस्तान्यज्ञिया देवानयन्तु यत आगताः ये भद्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनागुम् अनो पुनस्तान्यज्ञिया देवानयन्तु यत आगताः ये भद्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनागुम् अनो पुनस्तान्यज्ञिया देवानयन्तु यत आगताः ये भद्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनागुम् अनो पुनस्तान्यज्ञिया देवानयन्तु यत आगताः ऊषा त्वेतो नयतु पूषा त्वेतो नयतु पूषा त्वेतो नयतु पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा हस्तगृह्याश्विनौ त्वा हस्तगृह्याश्विनौ त्वा हस्तगृह्याश्विनौ त्वा अश्विनो त्वा प्रवहता गुम्रथेन अश्विनौ त्वा प्रवहता गुम्रथेन अश्विनौ त्वा प्रवहता गुम्रथेन अश्विनौ त्वा प्रवहता गुम्रथेन पूषा त्वेतो नयतु पूषा त्वेतो नयतु हस्तगृह्याश्विनो त्वा प्रवहता गुम्रथेन पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहता गुम्रथेन पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहता गुम्रथेन पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहता गुम्रथेन गृहान् गच्छ गृहपत्नी गृहां गच्छ गृहपत्नी गृहां गच्छ गृहपत्नी
गृहान् गच्छ गृहपत्नी गृहपत्नी यथा शोभशिनी गृहपत्नी गृहपत्नी यथा सोपशीनि वशिनी गृहपत्नी यथा वशिनी वशिनी सोपशीनि त्वं गृहपत्नी यथा सोपशीनि वशिनी त्वं वशिनी वशिनी त्वं वशिनी त्वं गृहपत्नी यथा सोपशिनी त्वं वशिनी त्वं विदथमवदसि वशिनी त्वं विदथमावदासि वशिनी त्वं विदथमावदासि वशिनी त्वं विदथमावदासि गृहान् गच्छ गृहपत्नी यथा शोभशिनी त्वं विदथमवदसि गृहान् गच्छ गृहपत्नी यथा सोवशिनी त्वं विदथमावदासि गृहान् गच्छ गृहपत्नी यथा सोवशिनी त्वं विदथमावदासि गृहान् गच्छ गृहपत्नी यथा सोवशिनी त्वं विदथमावदासि पूषा त्वेतो नयतु हस्तगृह्याश्विनो त्वा प्रवहता गुम्रथेन गृहान् गच्छ गृहपत्नी यथा शोभशिनी त्वं विदथमवदसि पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहता गुम्रथेन गृहान् गच्छ गृहपत्नी यथा सोवशिनी त्वं विदथमावदासि पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहता गुम्रथेन गृहान् गच्छ गृहपत्नी यथा सोवशिनी त्वं विदथमावदासि पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहत गुम्रथेन गृहान् गच्छ गृहपत्नी यथा सोवशिनी त्वं विदथमावदासि सि सुगं पन्थानं सुगं पन्थानं सुगं पन्थानं सुगं पन्थानं सुगं पन्थानमारुक्षम् सुगं पन्थानमारुक्षं सुगं पन्थानमारुक्षं सुगं पन्थानमारुक्षम् सुगं पन्थानमारुक्षमरिष्टग्स्वस्ति वाहनम् सुगं पन्थानमारुक्षमरिष्टगुं स्वस्ति वाहनम् सुगं पन्थानमारुक्षमरिष्टगुं स्वस्ति वाहनम् यस्मिन् वीरो यस्मिन् वीरो यस्मिन् वीरो यस्मिन् वीरो नरिष्यति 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 यस्मिन् वीरो नरिष्यति यस्मिन् वीरो यस्मिन् वीरो नरिष्यति यस्मिन् वीरो नरिष्यति यस्मिन् वीरो नरिष्यति अन्येषां विन्दते वसो अन्येषां विन्दते वसु अन्येषां विन्दते वसु अन्येषां विन्दते वसु यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसो
यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु विन्दते वसु सुगं बन्धानमारुक्षमरिष्टगस्वस्ति वाहनम् यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु सुगं पन्था नमारुक्षमरिष्टगुं स्वस्ति वाहनम् यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु सुगं पन्था नमारुक्षमरिष्टगुं स्वस्ति वाहनम् यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु पुरा ये वध्वः ये वध्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनगुम् अनु पुनस्तान्यज्ञिया देवानयन्तु यत आगताः पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहता गुम्रथेन गृहान् गच्छ गृहपत्नी गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं विदथमावदासि सुगं पन्थानमारुक्षमरिष्टगुं स्वस्ति वाहनम् यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु ये ये वध्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनगुम् अनु पुनस्तान्यज्ञिया देवानयन्तु यत आगताः पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहता गुम्रथेन गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं विदथमावदासि सुगं पन्थानमारुक्षमरिष्टगुं स्वस्ति वाहनम् यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु ये वध्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनगुम् अनु पुनस्तान्यज्ञिया देवानयन्तु यत आगताः पूषा त्वेतो नयतु हस्तगृह्याश्विनौ त्वा प्रवहता गुम्रथेन गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं विदथमावदासि सुगं पन्थानमारुक्षमरिष्टगुं स्वस्ति वाहनम् यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु या ओषधयो यावनस्पतयः या ओषधयो यावनस्पतयः या ओषधयो यावनस्पतयः या ओषधयो यावनस्पतयः यावनस्पतयो या नद्यो यावनस्पतयो या नद्यो यावनस्पतयो या नद्यो यावनस्पतयो या नद्यो या नद्यो या निधन्वा नियेवना या नद्यो या निधन्वा नियेवना या नद्यो या निधन्वा या भद्य या नद्यो या निधन्वा नियेवना या ओषधयो या वनस्पतयो या नद्यो या निधन्वा नियेवना या ओषधयो या वनस्पतयो या नद्यो या निधन्वा नियेवना या ओषधयो या वनस्पतयो या नद्यो या निधन्वा नियेवना या ओषधयो या वनस्पतयो या नद्यो या निधन्वा नियेवना
ते त्वा वधु प्रजावतीम् ते त्वा वधु प्रजावती ते त्वा वधु प्रजावती ते त्वा वधु प्रजावती प्रत्येमुञ्चत्वगुंहसः प्रत्वे मुञ्चत्वं प्रत्वे मुञ्चन्त्व मुञ्चन्त्वं प्रत्वे मुञ्चन्त्वगुंहसः प्रत्वे ये मुञ्चन् त्वा ये त्वा वधु प्रजावती ये त्वा वधु प्रजावतीं प्रत्येमुञ्चत्वगुंहसः ते त्वा वधु प्रजापतीं प्रत्वे मुञ्चन्त्वगुंहसः ते त्वा वधु प्रजापतीं प्रत्वे मुञ्चन्त्वगुंहसः ते त्वा वधु प्रजापतीं प्रत्वे मुञ्चन्त्वगुंहसः यावोषधयो या वनस्पतयो या नद्यो या निधन्वानि ये वनाः ये त्वा वधु प्रजावतीं प्रत्येमुञ्चन्त्वगुंहसः या ओषधयो या वनस्पतयो या नद्यो या निधन्वानि ये वनाः ते त्वा वधु प्रजापतीं प्रत्वे मुञ्चन्त्वगुंहसः या ओषधयो या वनस्पतयो या नद्यो या निधन्वानि ये वनाः ते त्वा वधु प्रजापतीं प्रत्वे मुञ्चन्त्वगुंहसः या ओषधयो या वनस्पतयो या नद्यो या निधन्वानि ये वनाः ते त्वा वधु ते त्वा वधु ते प्रजावतीं प्रत्वे मुञ्चन्त्वगुंहसः भद्रान् गृहान् सुमनसः भद्रान् गृहान् सुमनसः भद्रान् गृहान् सुमनसः भद्रान् गृहान् सुमनसः सुमनसः प्रपद्ये सुमनसः प्रपद्ये सुमनसः प्रपद्ये सुमनसः प्रपद्ये अवीरघ्नीम् अवीरघ्नी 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 वीरवतः सुवीरान् वीरवतः सुवीरान् वीरवत् वीरवतः सुवीरान् भद्रान् गृहान् सुमनसः प्रपद्ये वीरघ्नी वीरवतः सुवीरान् भद्रान् गृहान् सुमनसः प्रपद्ये वीरघ्नी वीरवतः सुवीरान् भद्रान् गृहान् सुमनसः प्रपद्ये वीरघ्नी वीरवतः सुवीरान् वीरवतः सुवीरान् भद्रान् प्रपद्ये वीरघ्नी वीरवतः सुवीरान् इरां वहतो इरां वहतो इरां वहतो इरां वहतो घृतमुक्षमाणाः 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 तेष्वहगुम् तेष्वहगुं तेष्वहगुं सुमनाः संविशानि सुमनः संविशानि सुमनः संविशानि सुमनः संविशानि
इरां वहतो घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशामि ईरां वहतो घृतमुक्षमाणास्तेष्वहगुं घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशानि ईरां वहतो घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशानि ईरां वहतो घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशानि भद्रान् गृहान् सुमनसः प्रपद्ये वीरघ्नि वीरवतः सुवीरान् पृथ्वी इदां वहतो घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशामि भद्रान् गृहान् सुमनसः प्रपद्ये वीरवतः वीरवतः सुवीराने सुवीरान् गिरां वहतो घृतमुक्षमाणास्तेष्वहं सुमनः संविशानि भद्रान् भद्रान् सुमनसः प्रपद्ये वीरवतः सुवीराने इरां वहतो घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशानि भद्रान् गृहान् सुमनसः प्रपद्ये वीरवतः सुवीराने इरां वहतो घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशानि पूरा बोल दे गुरुजी। नहीं या हाँ बोल दो 10 मिनट है गुरुजी। हो ये जाएगा। यावोषधयो यावनस्पतयो या यानद्यो ओषधयो यावनस्पतयो याभिधन्वानि ये यान वनाः ये त्वा ते त्वा वधु प्रजावतीं प्रत्वे मुञ्चन्त्वगुंहसः भद्रान् गृहान् सुमनसः प्रपद्ये वीरवतः सुवीराने इरां वहतो घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशानि ये वध्वश्चन्द्रं वहतुं बहुतं ये यक्ष्मायन्ति वध्वश्चन्द्रं जनार्दनो वहुतुं यक्ष्मायन्ति जनगुम् अनो पुनस्तान्यज्ञिया देवानयन्तु यत आगताः पूषात्वेतो नयतु हस्तगृह्याश्विनौ ऊत्वा प्रवहत गुम्रथेन गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं विदथमावदासि सुगं पन्थानमारुक्षमरिष्टगुं स्वस्ति वाहनम् यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु या ओषधयो या वनस्पतयो या नद्यो या निधन्वानि ये वनाः ते त्वां वधु प्रजापतीं प्रत्वे मुञ्चन्त्वगुंहसः भद्रान् गृहान् सुमनसः प्रपद्ये वीरवतः सुवीराने इरां वहतो घृतमुक्षमाणास्तेष्वहगुं सुमनः संविशानि ये वध्वश्चन्द्रं वहुतुं यक्ष्मायन्ति जनगुम् अनो पुनस्तान्यज्ञिया देवानयन्तु यत आगताः पूषात्वेतो नयतु हस्तगृह्याश्विनौ ऊत्वा प्रवहत गुम्रथेन गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं विदथमावदासि सुगं पन्थानमारुक्षमरिष्टगुं स्वस्ति वाहनम् यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु या ओषधयो या वनस्पतयो या नद्यो या निधन्वानि ये वनाः ते त्वां वधु प्रजापतीं प्रत्वे मुञ्चन्त्वगुंहसः भद्रान् गृहान् सुमनसः प्रपद्ये वीरवतः सुवीराने
इरां वहतो घृतमुक्षमाणास्ते श्वहगुं सुमनाः संविशानि ये वध्वश्चन्द्रं वहुतु यक्ष्मायन्ति जनागुम् अनो पुनस्तान् यज्ञिया देवानयन्तु यत आगताः ऊषात्वेतो नयतु हस्तगृह्याश्विनौ ऊत्वा प्रवहत गुम्रथेन गृहान् गच्छ गृहपत्नी यथा सोपशिनी त्वं विदथमावदासि सुगं पन्था नमारुक्षमरिष्टगुं स्वस्ति वाहनं यस्मिन् वीरो नरिष्यत्यन्येषां विन्दते वसु या ओषधयो या वनस्पतयो या नद्यो या निधन्वानि येवनाः ते त्वां वधुप्रजावतीं प्रत्वे मुञ्चन्त्वगुंहसः भद्रान् गृहान् सुमनसः प्रपद्ये वीरग्नी वीरवतः सुवीराने इरां वहतो कृतमुक्षमाणास्ते श्वहगुं सुमनाः संविशानि हरिः ओम। हरिः ओम। सम्यङ्न्यायकलापेन महता भारतेन च उपबृंहितवेदाय नमो व्यासाय विष्णवे।